गणेशपुराणं क्रीडाखण्ड एकोनविंशोऽध्यायः कूपकन्दरयोर्वधः। क उवाच बालकेन हतं श्रुत्वा ब्राह्मणं वेषधारिणं नरान्तको महादैत्यो कूपकं कन्दरासुरम् प्रेषयामास बलिनं ब्रह्मलब्धवरं तदा दत्त्वा बहूनि वस्त्राणि रत्नानि विविधानि च। दैत्योवाच गच्छतं सुमुहूर्तेन हन्तुं बालं तमाशु च नानोपायैर्मारितानां कुरु तन्निष्कृतिं बलात्। क उवाच एवं तेन समाज्ञप्ता वसुरो कूपकन्दरो सेनया च सुरङ्गिन्या गव्योतिं सम्प्रतस्ततुः निवृत्य सेनां च तत ईयतुर्भृशहर्षिता विचारं चक्रतुर्मार्गे कूपोऽहं कोपतामियाम्। बालो भवं क्रीडमाणं मयितं क्षिपयत्नतः मण्डूकरूपकोपस्थो भक्षयिष्यामि तत्क्षणात् अन्तर्धानं करिष्यावः कृत्वा कार्यं महत्तरम्। एवं तौ निश्चितमती काशीराजपुरं महत् प्रापं तुरभवत्कोपो महानृप नृपजिरे कन्दरो बालरूपो भूत् रन्तुं तेषु मनोदधे। राजा तददृशे कोपं सुजलं तं च हर्ष च यावत् पश्यति मध्ये सो मण्डूकं तं ददर्शः नदन्तं मञ्जुलां वाणीं पीतवर्णं भयानकं कन्दरो बालमध्यस्थो जगाद तं विनायकम्। बहिर्यायी महाबाहो पश्य कूपं मनोहरम् ददर्श कूपं बालैः स बहिरागत्य तत्क्षणात् अत्यन्तं सुन्दरं दृष्ट्वा तं कूपं बालकैः सह चिक्रीडे विविधैर्भावैर्नानानिलयनैरपि। मध्याह्ने जलमध्यस्थाः शिशुं चोस्ते परस्परं मज्जनोन्मज्जनं चक्रो कारयन्त परस्परम्। उड्डाणं जलमध्ये ते दूरादागत्य चक्रिरे एवं रमित्वा ते तत्र गृहान् गन्तुं समुद्यताः। तावत् विनायकोपश्य जलमध्ये निजं वपुः जानं स्तर्तुं जले सर्वान् पश्यन्नासीत् बहिः पुरा। तावन्नुनोद तं दुष्टो जलमध्ये स कन्दरः अगाधं तज्जलं ज्ञात्वा लोडयामास लीलया। स्वेच्छया रमणो लक्ष्म्या क्षीराब्धिमिव वाडवः अधो याति मुहूर्तं स उपरिष्टात् तथैव च। मायामास्थाय सगणो मज्जितुं समजायत चरणो हस्तकमले चिक्षेप बहुधा शिशुः लुलुपु सर्वशो बालास्तावत्तेन धृतो बलात्। चरणे कन्दरो नीतस्तत्कोपतलमादरात्
अमज्जयद्बलात्तं च मुञ्च मुम चेति सोऽब्रवीत् विनायकोऽपि तं प्रोचे मुच मुञ्चेति मामपि उभौ समबलौ तौ तु मज्जनोन्मज्जने हिरण्यकशिपुर्लक्ष्मी नृसिंहाविव दुर्धरो अधस्ताद् बहुकालं तौ गतौ ज्ञात्वा केलार्भकाः चक्रुरार्तस्वरं दुष्टं मृतो बाल इति स्फुटम् अपशब्दं तथा श्रुत्वा ययुस्त्रीवृद्धबालकाः काशीराजोऽपि चक्रोश किं कार्यमिति चाब्रवीत् अगाधनीरे कूपेऽस्मिन् कथं जीवेत् स बालकः कोऽप्युचे चापरप्राह शीघ्रं निस्सारितो यदि उपायो भवित कश्चित् जीवमायास्य निश्चितम् येन यत् प्रार्थ्य ते दास्ये तदस्मै जीवितं स्वकम् निष्काश्यतां बहिर्बालो वेगेन च बलेन च इति राजवचः श्रुत्वा कूपमध्ये गताश्रयः मग्नास्ते दैत्यकृतया मायया नापरो जनः अवर्तं तु मनश्चक्रे ततो राजा शोचतम् राजोवाच किं मया कारिदुरितं येन मे दुःखमीदृशम् कथं बालो मया नीतः स्खार्तं दुःखदोऽभवत् दर्शयिष्ये कथं तस्य पितृभ्यां मुखमेव च जनाय वा कथमिदं कथमस्य मृत्युर्भवेत् निरस्थान्यत् अरिष्टानि महान्ति बालकेनः कथमस्म वशं यातो न जाने देवचेष्टितम् एवं सर्वेषु शोचत्सु स्त्रीवृद्धबालकेषु च मण्डूकरूपी कूपस्थो व्याधाय मुखमास्थितः तावदेवागतो बालो नोदितकन्दरेण सह तेनापि नोदितो दैत्यो दैत्यास्येऽन्यपतत्कलः भक्षयामास कूपस्थं मत्स्यो मत्स्यभिवालगुः गिलितो बाल इति स निजरूपं समास्थितः कूपोऽपि गगनस्पर्धां चक्रे श्लाघ्यां यशीर्जितां सर्वेषामेव दैत्यानाम् आण्डृण्यं गतवानहम् इत्युज्जहर्षमनसा मत्वा देवम् अविक्रमम् कन्दरस्तो रुषाविष्टो विधार्यास्य महोदरम् निर्गम्य वेगमास्थाय स बालोऽन्तर्हि तक्षणात् विदारितं मे जठरम् इति कोपोऽपि कन्दरम् अदशत् कण्ठदेशे स जीवग्राहं रुषा तदा एवं परस्परवदात् पपितो विह्वलो भृशम् पादहस्तावमर्देन चूर्णितं नगरं कियत् यथा सुन्दोपसुन्दौ तु परस्परवधान्मृतो परस्परवधात्तद्वन् मृतौ तौ कूपकन्दरो राजभृत्यैरपाकृष्य त्यक्तौ तौ नगरात् बहिः तत्क्षणात् अजीरे कूपो
विदधे स विनायकः ददृशे पूर्ववत् क्रीडन् सर्वबालयुतो जनैः आश्चर्यं मेनीरे तत्र बाला राजा जना अपि ऊचो परस्परं केचित् कापट्यं येन युज्यते आमूलान् नश्यते सोऽथ स्वयमेव न संशयः पतङ्गो दीपनाशार्थम् आयाति नश्यते यथा अस्य चालयितुं शक्तो न स्यात् कालोऽपि रोम च दृष्टं बहुविधं चास्य सामर्थ्यम् अवतारिणः जेतुमीशं गतः कामः स्ययं भस्मत्वमागतः काशीराजस्तु तच्छ्रुत्वा सत्यं सत्यम् इति ब्रुवन् ददौ दानानि विप्रेभ्यो विससर्ज प्रपूज्यतान् विनायकं नमस्कृत्य गतालोकानि जान् गृहान् केचित् आलिङ्ग्य तं बालं ययोराज्ञा प्रपूजितं देवाश्च पुष्पवर्षाणि मुमुचुस्तुष्टुर्जनाः कवच एवं न ज्ञायते ब्रह्मन् कार्याकार्यं मरुद्बलं मायारस्वरूपं पुंभाग्यं राक्षसाचरणं मुने अवतार गुणावापि न ज्ञेय परमात्मनः अवतारा गुणावापि न ज्ञेय परमात्मनः इति श्रीगणेशपुराणे क्रीडाखण्डे कोपकन्दरवधो नामैकोनविंशतितमोऽध्यायः।